श्रीरङ्गनाथपादुकासहस्रं पद्धति 31 निर्वेदपद्धतिः। अनुष्टुप् प्रपद्ये पादुकां देवी परविद्यामिव स्वयं यामर्पयति दीनानां दयमानो जगद्गुरुः। वसन्तमालिका अपि जन्मनि पादुके परस्मिन्ननखैः कर्मभिरीदृशो भवेयं य इमे विनयेन रङ्गभर्तुः समये त्वां पदयोः समर्पयन्ति। परिवर्तयिता पितामहादीन् त्वमिवानन्दमसौ वहत्यनेहा अधुनापि न शौरिपादुके त्वामनखालम्बनमभ्युपैति चित्तम्। कमलाध्युषिते निधौ निरीहे सुलभे तिष्ठति रङ्गकोशमध्ये त्वयि तत्प्रतिलम्भने स्थितायां परमन्विच्छति पादुके मनो मे। वसन्ततिलकम् यद्यप्यहं तरलधीस्तव न स्मरेयं न स्मर्तुमर्हसि कथं भवती स्वयं मे। वत्से विहारकुतुकं कलयत्यवस्था का नाम केशवपदावनि वत्सलायाः। माधर्मुकुन्दकरुणामपि निह्नुवानात् किं वा परं किमपि किल्बिषदो मदीयात्। गाढं गृहीतचरणागमनापदेशात् तत्प्रेरणप्रणयिनी तव चेन्नलीला। क्षीबासि काञ्चनपदावनि कैडभारेः पादारविन्दमकरन्दनिषेवणेन देवि त्वदन्तिकजुषः कथमन्यथा मे दीनाक्षराणि न शृणोषि दयाधिका त्वम्। मादस्त्वदर्पितभरस्य मुकुन्दपादे भद्रे तराणि यदि नाम भवन्ति भूयः कीर्तिः प्रपन्नपरिरक्षणदीक्षिताया किं न त्रपेद तव काञ्चनपादरक्षे। द्वौ वारिगद्विरसनप्रबलान्तरायैर्दूये पदावनि दुराढ्यबिलप्रवेशैः तद्रङ्गधाम निरपाय धनोत्तरायां त्वय्येव विश्रमयमङ्क्षुमनोरथं मे। व्यामुह्यतां त्रिविधतापमये निदाखे मायाविशेषजनितासु मरीचिकासु संस्पृष्टशौरिचरणाचरणावनित्वं स्थेया स्वयं भवसि नश्चरमे पुमर्थे। अच्छेद्यया विषयवागुरया निबद्धान् दीनान् जनार्दनपदावनि सत्पथस्था। प्रायक्रमेण भवती परिगृह्य मौलौ कालेन मोचयधि न कृपया सनाथा। संवाहिकाचरणयोर्मणिपादरक्षे देवस्य रङ्गवसतेर्दयिता ननु त्वं कस्त्वां निवारयितुमर्हति योजयन्तीं मादस्वयं गुणगणेषु ममापराधान्।
किं वा भविष्यति परं कलुषैकवृत्तेरेतावदाप्यनुपजातमनेहसा मे एकं तदस्ति यदि पश्यसि पादुके ते पद्मासहायपदपङ्कजभोगसाम्यम्। मालिनी विविधविषयचिन्तासन्तताभिश्चिरं मां जनितकलुषमिद्धं देवि दुर्वासनाभिः पदसरसिजयोत्स्वं पादुके रङ्गभर्तुः परिमलपरिवाहैः पावनैर्वासयेथाः शरणमधिगतस्त्वां शार्ङ्गिणः पादरक्षे सकृदपि विनियुक्तं त्वत्सपर्याधिकारे पुनरपि कथमेनं हस्तमुत्तानयेयं धनमदमुदितानां मानवानां समाजे यदि किमपि समीहे कर्म कर्तुं यथावत्प्रतिपदमुपजातैः प्रत्यवेयां निमित्तैः अवधिरसि यदि त्वं तत्र नैमित्तिकानां शरणमिह न किं मे शौरिपादा वनिस्याः। मन्दाक्रान्ता अन्तर्लीनैरकपरिकरैराविलाचित्तवृत्तिशब्दादीनां परवशतया दुर्जयानीन्द्रियाणि विष्णोः पादप्रणयिनि चिरादस्य मे दुःखसिन्धोः पारं प्रप्यं भवति परया विद्यया वा त्वया वा। गोमायूनां मलयपवने तस्कराणां हिमांशौ दुर्वृत्तानां सुचरितमये सत्पथे त्वत्सनाथे तत्त्वज्ञाने तरलमनसां शार्ङ्गिणः पादरक्षे नित्योद्वेगो भवति नियतेरीदृशी दुर्विनीतिः। काले जन्तून् कलुषकरणे क्षिप्रमाकारयन्त्या घोरं नाहं यमपरिषदो घोषमाकर्णयेयं श्रीमद्रङ्गेश्वरचरणयोरन्तरङ्गैः प्रयुक्तं सेवाह्वानं सपदि शृणुयां पादुकासेवकेति। गीति पाषाणकल्पमन्दे परिचितगौतमपरिग्रहन्यायात् पदिपदपरिचरणार्हं परिणमयमुकुन्दपादरक्षिणि माम्। इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथ पादुकासहस्रे निर्वेदपद्धतिरेगत्रिंशी। ॐ